अथ शिवस्तोत्रम्। जय शङ्कर पार्वतीपते मृडशम्भो शशिखण्डमण्डन मदनान्तक भक्तवत्सल प्रिय कैलासदयासुधाम्बुधे सदुपाय कथा स्वपण्डितो हृदये दुःखशरेण खण्डितः शशिखण्डशिखण्डमण्डनम् शरणं यामि शरण्यमीश्वरम् महतः परितः प्रसर्पतः तमसो दर्शनभेदिनोऽभिधे दीननाथ इव स्वतेजसा हृदयव्योम्निमनागुदेहिनः न वयं तव चर्मचक्षुषा पदवीमप्युपवीक्षितुं क्षमाः कृपया भयदेन चक्षुषा सकलेनेश विलोकयाशुनः त्वदनुस्मृतिरेव पावनी स्तुतियुक्ता न हि वक्तुमीशसा मधुरं हि पयस्वभावतो ननु कीदृक्सितशर्करान्वितम् सविशोऽप्यमृतायते भवान् शवमुण्डाभरणोऽपि पावनः भव एव भवान्तकसताम् समदृष्टिर्विषमे क्षणोऽपि सन् अपि शूलधरो निरामयो दृढवैराग्यरतोऽपि राघवान् अपि भैक्ष्यचरो महेश्वरः चरितं चित्रमिदं हि ते प्रभो वितरत्यभिवाञ्छितं दृशा परिदृष्टः किल कल्पपादपः हृदये स्मृत एव धीमते नमतेऽभीष्टफलप्रदो भवान् सहसैव भुजङ्गपाशवान् विनिगृह्णाति न यावदन्तकः अभयं कुरु तावदाशु मे गतजीवस्य पुनः किमौषधैः सविषैरिव भोगपन्नगैः विषयैरेभिरलं परीक्षतम् अमृतैरिव सम्भ्रमेण माम् अभिषिञ्चाशु दयावलोकनैः मुनयो बहवोऽद्यधन्यताम् गमिता स्वाभिमतार्थदर्शिनः करुणाकरयेन तेन माम् अवसन्नं ननु पश्य चक्षुषा प्रणमाम्यथयामि चापरम् शरणं कं कृपणाभयप्रदम् विरहीव विभो प्रियामयम् परिपश्यामि भवन्मयं जगत् बहवो भवतानुकम्पिताः किमितीशाननमानुकम्पसे दधता किमु मन्दराचलम् परमाणुः कमठेन दुर्धरः अशुचिं यदि मानुमन्यसे किमिदं मूर्ध्निकपालदामते उत शाठ्यमसाधु सङ्गिनम् विषलक्ष्मासि न किं द्विजिह्वदृक्
क्वदृशं विदधामि किं करोम्यनुतिष्ठामि कथं भयाकुलः क्व नु तिष्ठसि रक्ष रक्ष माम् मयि शम्भो शरणागतोऽस्मि ते विलुठाम्यवनौ किमाकुलः किमुरोहन्मि शिरश्चिनद्मि वा किमुरोदिमिरारटीमि किम् कृपणं मां नय दीक्षसे प्रभो शिव सर्वग सर्वशर्मदम् प्रणतो देवदयां कुरुष्व मे नम ईश्वरनाथ दिक्पते पुनरेवेश नमो नमोऽस्तु ते शरणं तरुणेन्दुशेखरः शरणं मे गिरिराजकन्यका शरणं पुनरेव तावुभौ शरणं नान्यदुपैमि दैवतम् उपमन्युकृतं स्तवोत्तमम् जपतः शम्भुसमीपवर्तिनः अभिवाञ्छितभाग्यसम्पदः परमायुः प्रददाति शङ्करः उपमन्युकृतं स्तवोत्तमम् प्रजपेद्यस्तु शिवस्य सन्निधौ शिवलोकमवाप्य सोचिरात् सह तेनैव शिवेन मोदते शिवलोकमवाप्य सोचिरात् सह तेनैव शिवेन मोदते।